ಶ್ರೀಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಸ್ಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅದ್ಯತನ ಶ್ಲೋಕಃ ಅತ್ರ ವರ್ತತೆ. ಉದಯೇ ಬ್ರಹ್ಮರೂಪೋऽಯಂ ಮಧ್ಯಾಹ್ನ ಹೇತುಮಹೇಶ್ವರಃ ಅಸ್ತಮಾನೆ ಸ್ವಯಂ ವಿಷ್ಣುಃ ತ್ರಯೀ ಮೂರ್ತಿರ್ದಿವಾಕರಃ. ಅಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಪದಚ್ಛೇದಃ ಏವಂ ಭವೇತ್. ಉದಯೇ ಬ್ರಹ್ಮರೂಪಃ ಅಯಂ ಮಧ್ಯಾಹ್ನೆ ಮಧ್ಯಾಹ್ನೆ ತು ಮಹೇಶ್ವರಃ ಸಮಸ್ತಪದಂ ಮಹಾ ಈಶ್ವರಃ ಇತಿ ಸಂಧಿವಿಚ್ಛೇದಃ. ಮಹೇಶ್ವರಃ ಅಸ್ತಮಾನೆ ಸ್ವಯಂ ವಿಷ್ಣುಃ ತ್ರಯೀ ಮೂರ್ತಿಃ ದಿವಾಕರಃ ದಿವಾಕರಃ. ಇದಾನಿಂ ಅನ್ವಯಂ ಪಶ್ಯಾಮ ಜಾನೀಮ. ಅಯಂ ಉದಯೇ ಬ್ರಹ್ಮರೂಪಃ ಮಧ್ಯಾಹ್ನೆ ತು ಮಹೇಶ್ವರಃ ಅಸ್ತಮಾನೆ ಸ್ವಯಂ ವಿಷ್ಣುಃ ಅಸ್ತಿ ಏಷಃ ದಿವಾಕರಃ. ಅತಃ ದಿವಾಕರಃ ತ್ರಯೀ ಮೂರ್ತಿಃ. एतस्य श्लोकस्य सामान्यम् अर्थं संस्कृतभाषया जानीमः. अत्र सूर्यदेवस्य प्रार्थना अस्ति, दिवाकरस्य प्रार्थना अस्ति. दिवाकरः दिवां करोति. सः यदा सः आगच्छति तदा दिवा अथवा दिनं भवति, सम्भवति. अतः सः दिनकरः, भास्करः, दिवाकरः. अयं भास्करः रविः उदये उदयकाले सूर्योदयसमये सः प्रातःकाले ब्रह्मरूपः भवति. यथा ब्रह्मा सृष्टिकार्यं करोति तथैव सूर्योदयसमये सर्वेपि जीविनः स्वकार्याणि कर्तुम् उत्सुकाः भवन्ति. तेषाम् एकं दिनं, नूतनं दिनम् आरप्स्यते. अतः सृष्टिसमयः भवति. तस्मिन् समये सूर्यः ब्रह्मणः कार्यं, सृष्टिकार्यं करोति. अतः सः ब्रह्मरूपः. ब्रह्मणः रूपं यस्य सः. मध्याह्ने तु अन्हः मध्यभागे अथवा दिनस्य मध्यभागे सः अत्यन्तप्रकाशमानः भवति. तस्य किरणाः तीक्ष्णाः भवन्ति. अतः सः रुद्रस्वरूपः भवति. सः साक्षात् महेश्वरः. मध्याह्ने महेश्वरः भवति भास्करः. अस्तमानसमये, सूर्यास्तसमये सः अत्यन्त आह्लादकरः भवति, अत्यन्तरमणीयः भवति, प्रसन्नः भवति. सः साक्षात् स्वयं साक्षात् विष्णुः, महाविष्णुः भवति. अतः एषः दिवाकरः एवं सृष्टि स्थिति लयादि कार्याणि ये त्रिमूर्तयः कुर्वन्ति तेषां स्वभावम् आवहति अथवा तेषां कर्तव्यं निर्वहति इति कारणतः एषः भास्करः, दिवाकरः, सूर्यदेवः साक्षात् त्रिमूर्तिस्वरूपः इति वयम् अत्र प्रार्थनां कुर्मः. अयं श्लोकः अनुष्टुप् छन्दसि विद्यते. गायाम. उदये ब्रह्मरूपोऽयं मध्याह्ने तु महेश्वरः अस्तमाने स्वयं विष्णुः त्रयी मूर्तिर्दिवाकरः. एतस्य अर्थं वयं ज्ञातवन्तः, श्लोकमपि पठितवन्तः. भवन्तः श्लोकस्य अभ्यासं कृत्वा कण्ठपाठं कुर्वन्तु. शुभमस्तु. धन्यवादः.